अकारान्तः पुल्लिङ्गः अन्य शब्दः। अकारान्तः पुल्लिङ्गः अन्य शब्दः। अन्यः अन्यः अन्यौ अन्यौ अन्ये अन्ये हे अन्य हे अन्य हे अन्यौ हे अन्यौ हे अन्ये हे अन्ये अन्यम् अन्यम् अन्यौ अन्यौ अन्यान् अन्यान् अन्येन अन्येन अन्याभ्याम् अन्याभ्याम् अन्यैः अन्यैः अन्यस्मै अन्यस्मै अन्याभ्याम् अन्याभ्याम् अन्येभ्यः अन्येभ्यः अन्यस्मात् अन्यस्मात् अन्याभ्याम् अन्याभ्याम् अन्येभ्यः अन्येभ्यः अन्यस्य अन्यस्य अन्ययोः अन्ययोः अन्येषाम् अन्येषाम् अन्यस्मिन् अन्यस्मिन् अन्ययोः अन्ययोः अन्येषु अन्येषु अन्यः अन्यौ अन्ये अन्यः अन्यौ अन्ये अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये हे अन्य हे अन्यौ हे अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्यम् अन्यौ अन्यान् अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्येन अन्याभ्याम् अन्यैः अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्य अन्ययोः अन्येषाम् अन्यस्य अन्ययोः अन्येषाम् अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यस्मिन् अन्ययोः अन्येषु अन्यस्मिन् अन्ययोः अन्येषु अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्यः अन्यौ अन्ये
हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु अकारान्तः पुल्लिङ्गः अन्य शब्दः अन्यः अन्यौ अन्ये हे अन्य हे अन्यौ हे अन्ये अन्यम् अन्यौ अन्यान् अन्येन अन्याभ्याम् अन्यैः अन्यस्मै अन्याभ्याम् अन्येभ्यः अन्यस्मात् अन्याभ्याम् अन्येभ्यः अन्यस्य अन्ययोः अन्येषाम् अन्यस्मिन् अन्ययोः अन्येषु